समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चं च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये जटामुकुटसंयुक्तां स्थिरासन समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चं च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये जटामुकुटसंयुक्तां स्थिरासन समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चं च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये जटामुकुटसंयुक्तां स्थिरासन समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चं च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये जटामुकुटसंयुक्तां स्थिरासन समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चं च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये जटामुकुटसंयुक्तां स्थिरासन समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चं च मौक्तिकं चापि धारिणं
संकाशां करुणा पूरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासन समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पूरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासन समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पूरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासन समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पूरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासन समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पूरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासन समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पूरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये।
जटामुकुटसंयुक्तां स्थिरासना समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चं च मौक्तिकं चापि धारिणम् दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये जटामुकुटसंयुक्तां स्थिरासना समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चं च मौक्तिकं चापि धारिणम् दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये जटामुकुटसंयुक्तां स्थिरासना समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चं च मौक्तिकं चापि धारिणम् दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये जटामुकुटसंयुक्तां स्थिरासना समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चं च मौक्तिकं चापि धारिणम् दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये जटामुकुटसंयुक्तां स्थिरासना समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चं च मौक्तिकं चापि धारिणम् दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये जटामुकुटसंयुक्तां स्थिरासना समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चं च मौक्तिकं
चापि धारिणम् दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च संतानलक्ष्मीमिष्टार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासना समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च संतानलक्ष्मीमिष्टार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासना समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च संतानलक्ष्मीमिष्टार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासना समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च संतानलक्ष्मीमिष्टार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासना समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च संतानलक्ष्मीमिष्टार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासना समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां
मिष्टार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासन समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये। कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः। बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासन समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये। कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः। बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासन समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये। कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः। बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासन समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये। कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः। बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासन समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये। कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः। बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासन
समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चं च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये जटामुकुटसंयुक्तां स्थिरासन समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चं च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये जटामुकुटसंयुक्तां स्थिरासन समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चं च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये जटामुकुटसंयुक्तां स्थिरासन समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चं च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये जटामुकुटसंयुक्तां स्थिरासन समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चं च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये जटामुकुटसंयुक्तां स्थिरासन समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चं च मौक्तिकं चापि धारिणं
दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासना समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासना समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासना समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासना समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासना समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च
सन्तानलक्ष्मीमिष्ठार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासन समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये। कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः। बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्ठार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासन समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये। कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः। बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्ठार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासन समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये। कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः। बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्ठार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासन समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये। कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः। बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्ठार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासन समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये। कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः। बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्ठार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासन
समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये जटामुकुटसंयुक्तां स्थिरासन समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये जटामुकुटसंयुक्तां स्थिरासन समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये जटामुकुटसंयुक्तां स्थिरासन समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये जटामुकुटसंयुक्तां स्थिरासन समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये जटामुकुटसंयुक्तां स्थिरासन समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं
दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासना समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासना समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासना समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासना समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासना समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च
सन्तानलक्ष्मीमिष्टार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासना समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये। कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः। बालसेनानी सङ्काशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासना समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये। कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः। बालसेनानी सङ्काशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासना समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये। कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः। बालसेनानी सङ्काशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासना समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये। कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः। बालसेनानी सङ्काशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये। जटामुकुटसंयुक्तां स्थिरासना समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये। कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणं दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः। बालसेनानी सङ्काशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये। जटामुकुटसंयुक्तां
समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणम् दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये जटामुकुटसंयुक्तां स्थिरासन समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणम् दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये जटामुकुटसंयुक्तां स्थिरासन समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणम् दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये जटामुकुटसंयुक्तां स्थिरासन समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणम् दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये जटामुकुटसंयुक्तां स्थिरासन समन्विताम् अभयं करकञ्चैव पूर्णकुम्भं भुजद्वये कञ्चुकं छन्दविच्चञ्च मौक्तिकं चापि धारिणम् दीपचामरनारिभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानी संकाशां करुणा पुरिताननां महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थ सिद्धये